अथ ज्ञानसाधन निरूपणम् प्राजापत्यो हारुणिः सुपर्णेयः प्रजापतिं पितरमुपससार किं भगवन्तः परमौ वदन्तीति तस्मै प्रोवाच सत्येन वायुरावाति सत्येनादित्यो रोचते दिवि सत्यौ वाचः प्रतिष्ठा सत्ये सर्वं प्रतिष्ठितं तस्मात् सत्यं परमौ वदन्ति तपसा देवा देवतामग्र आयन्तपसर्षयः सुवरन्ववन्दन् तपसा सपत्नान् प्रणुदामारातिस्तपसि सर्वं प्रतिष्ठितं तस्मात् तपः परमौ वदन्ति दमेन दान्ताः किल्बिषमवधून्वन्ति दमेन ब्रह्मचारिणः सुवरगच्छन्दमो भूतानां दुराधर्षन् दमे सर्वं प्रतिष्ठितं तस्माद्दमः परमौ वदन्ति शमेन शान्ताः शिवमाचरन्ति शमेन नाकं मुनयोन्ववन्दन्छमो भूतानां दुराधर्षन् क्षमे सर्वं प्रतिष्ठितं तस्मात् क्षमः परमौ वदन्ति दानैर्यज्ञानावरूथं दक्षिणा लोके दातारघुं सर्वभूतान्युपजीवन्ति दानेनारातिरपानुदन्त दानेन द्विषन्तो मित्रा भवन्ति दाने सर्वं प्रतिष्ठितं तस्मात् दानं परमौ वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठं प्रजा उपसर्पन्ति धर्मेण पापमपनुदति धर्मे सर्वं प्रतिष्ठितं तस्मात् धर्मं परमौ वदन्ति प्रजननौ वै प्रतिष्ठा लोके साधु प्रजाया आस्तन्तुं तन्वानः पितृणामनृणो भवति तदेव तस्या अनृणं तस्मात् प्रजननं परमौ वदन्त्यज्ञयो वैत्रयी विद्या देवयानः पन्था गार्हपत्यरुक्पृथिवी रथन्तरमन्वाहार्यपचनैयजुरन्तरिक्षौ वामदेव्यमाहवनीयः सामसुवर्गो लोको बृहत्तस्मादग्नीन् परमौ वदन्त्यग्निहोत्रगुं सायं प्रातर्गृहाणान्निष्कृतिस्विष्टगुं सुहृतैर्यज्ञक्रतूनां प्रायणगुं सुवर्गस्य लोकस्य ज्योतिस्तस्मादग्नि होत्रं परमौ वदन्ति यज्ञ इति यज्ञेन हि देवादिवङ्गता यज्ञेनासुरानपानुदन्त यज्ञेन द्विषन्तो मित्रा भवन्ति यज्ञे सर्वं प्रतिष्ठितं तस्माद्यज्ञं परमौ वदन्ति मानसौ वै प्राजापत्यं पवित्रं मानसेन मनसा साधु पश्यति मानसा ऋषयः प्रजा असृजन्त मानसे सर्वं प्रतिष्ठितं तस्मान्मानसं परमौ वदन्ति न्यास इत्याहुर्मनीषिणो ब्रह्माणं ब्रह्मा विश्वः कतमस्वयंभु प्रजापतिः संवत्सर इति संवत्सरोऽसावादित्यो य एष आदित्ये पुरुषः स परमेष्ठी ब्रह्मात्मा याभिरादित्यस्तपति रश्मिभिस्ताभिः पर्जन्यो वर्षति पर्जन्येनौषधि वनस्पतयः प्रजायन्त ओषधिवनस्पतिभिरन्नं भवत्यन्नेन प्राणाः प्राणैर्बलं बलेनस्तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिश्शान्त्या चित्तं चित्तं
स्मृतेन स्मृतिगस्मृत्या स्मारगस्मारेण विज्ञानौ विज्ञानेनात्मानौ वेदयति तस्मादन्नन्दधन् सर्वा आण्येतानि ददात्यन्नात् प्राणा भवन्ति भूतानाम् प्राणैर्मनो मनसश्च विज्ञानौ विज्ञानादानन्दो ब्रह्मयोनिः स वा एष पुरुषः पञ्चधा पञ्चात्मा येन सर्वमिदं प्रोतं पृथिवी चान्तरिक्षं च द्यौश्च दिशश्च वान्तरदिशाश्च स वै सर्वमिदं जगत्स स भूतगं स भव्यं जिज्ञास क्लृप्तरतचारयिष्ठा श्रद्धा सत्यो महस्वान् तपसोपरिष्टाज्ञात्वा तमेवं मनसा हृदा च भूयो न मृत्युमुपयाहि विद्वान् तस्मान्न्यासमेषां तपसामतिरिक्त माहुर्वसुरण्वो विभूरसि प्राणे त्वमसि सन्धाता ब्रह्मन् त्वमसि विश्वधृत्तेजोदास्त्वमस्यग्निरसि वर्चोदा स्त्वमसि सूर्यस्य द्युम्नोदास्त्वमसि चन्द्रमस उपयामगृहीतोऽसि ब्रह्मणे एत्वा महस ओमित्यात्मानैयुञ्जीतैतद्वै महोपनिषदन् देवानान् गुह्यय एवौ वेद ब्रह्मणो महिमानमाप्नोति तस्माद् ब्रह्मणो महिमानमित्युपनिषत् ॐ शान्ति शान्ति शान्तिः।